श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्। ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। बृहस्पतिस्त्वा साधयतु साधयतु पृथिव्याः पृष्ठे पृष्ठे ज्योतिष्मतीं विश्वस्मै प्राणाय पानाय प्राणायेति प्राणाय अपानाय विश्वम् अपानायेत्यपानाय विश्वम् ज्योतिर्यच्छाग्निः अग्निस्ते तेऽधिपतिः अधिपतिर्विश्वकर्मा अधिपतिरित्यधिपतिः विश्वकर्मा त्वा विश्वकर्मेति विश्वकर्मा त्वा साधयत्वन्तरिक्षस्य पृष्ठे ज्योतिष्मतीं विश्वस्मै प्राणाय पानाय प्राणायेति प्राणाय अपानाय विश्वम् अपानायेत्यपानाय विश्वम् ज्योतिर्यच्छ वायुस्ते तेऽधिपतिः अधिपतिः प्रजापतिः अधिपतिरित्यधिपतिः प्रजापतिस्त्वा प्रजापतिरिति प्रजापतिः त्वा साधयतु दिवः पृष्ठे ज्योतिष्मतीं विश्वस्मै प्राणाय पानाय प्राणायेति प्राणाय अपानाय विश्वम् अपानायेत्यपानाय विश्वम् ज्योतिर्यच्छ परमेष्ठी तेऽधिपतिः अधिपतिः पुरोवातसनिः अधिपतिरित्यधिपतिः पुरोवातसनिरिति पुरोवातसनिः अस्य अभ्रसनिरित्यभ्रसनिः असि विद्युत्सनिरसि विद्युत्सनिरिति विद्युत्सनिः असि स्तनयित्नुसनिरसि स्तनयित्नुसनिरिति स्तनयित्नुसनिः असि वृष्टिसनिरसि वृष्टिसनिरिति वृष्टिसनिः अस्यग्नेर्यान्यसि असि देवानामग्नेयान्यसि अग्नेयानीत्यग्नेयानी असि वायोर्यान्यसि असि देवानां वायोयान्यसि वायोयानीति वायोयानी अस्यन्तरिक्षस्य यान्यसि असि देवानामन्तरिक्षयानी अन्तरिक्षयान्यसि अन्तरिक्षयानीत्यन्तरिक्षयानी अन्तरिक्षमसि अन्तरिक्षाय त्वा सलिलाय त्वा सरुणीकाय त्वा सतीकाय त्वा सतीकायेति सतीकाय त्वा केताय त्वा प्रचेतसे त्वा प्रचेतसगिति प्रचेतसे त्वा विवस्वते त्वा दिवस्त्वा ज्योतिष आदित्येभ्यस्त्वा ऋचे त्वा रुचे त्वा द्युते त्वा भासे त्वा ज्योतिषे त्वा यशोदां त्वा यशोदामिति यशः तां त्वा यशसि तेजोदां त्वा तेजोदामिति तेजः तां
त्वा तेजसि तेजसि पयोदाम् पयोदाम् त्वा पयोदामिति पयः दाम् त्वा पयसि पयसि वर्चोदाम् वर्चोदाम् त्वा वर्चोदामिति वर्चः दाम् त्वा वर्चसि वर्चसि द्रविणोदाम् द्रविणोदाम् त्वा द्रविणोदामिति द्रविणः दाम् त्वा द्रविणे द्रविणे साधयामि साधयामि तेन तेन ऋषिणा ऋषिणा तेन तेन ब्रह्मणा ब्रह्मणा तया तया देवतया देवतयाङ्गिरस्वत् अङ्गिरस्वद्ध्रुवा ध्रुवा सीद सीदेति सीद भूयस्कृतसि भूयस्कृतिति भूयः कृत् असि वरिवस्कृत् वरिवस्कृतसि वरिवस्कृतिति वरिवः कृत् असि प्राची प्राच्यसि अस्यूर्ध्वा ऊर्ध्वासि अस्यन्तरिक्षसत् अन्तरिक्षसदसि अन्तरिक्षसदित्यन्तरिक्षसत् अस्यन्तरिक्षे अन्तरिक्षे सीद सीदाप्सुषत् अप्सुषदसि अप्सुषदित्यप्सुषत् असि श्येन सत् श्येन सदसि श्येन सदिति श्येन सत् असि गृध्रसत् गृध्रसदसि गृध्रसदिति गृध्रसत् असि सुपर्णसत् सुपर्णसदसि सुपर्णसदिति सुपर्णसत् असि नाकसत् नाकसदसि नाकसदिति नाकसत् असि पृथिव्याः पृथिव्यास्त्वा त्वा द्रविणे द्रविणे साधयामि साधयाम्यन्तरिक्षस्य अन्तरिक्षस्य त्वा त्वा द्रविणे द्रविणे साधयामि साधयामि दिवः दिवस्त्वा त्वा द्रविणे द्रविणे साधयामि साधयामि दिशाम् दिशाम् त्वा त्वा द्रविणे द्रविणे साधयामि साधयामि द्रविणोदाम् द्रविणोदाम् त्वा द्रविणोदामिति द्रविणः दाम् त्वा द्रविणे द्रविणे साधयामि साधयामि प्राणम् प्राणम् मे प्राणमिति प्राणम् मे पाहि पाह्यपानम् अपानम् मे अपानमित्यपानम् मे पाहि पाहि व्यानम् व्यानम् मे व्यानमिति वीअनम् मे पाहि पाह्यायुः आयुर्मे मे पाहि पाहि विश्वायुः विश्वायुर्मे विश्वायुरिति विश्व आयुः मे पाहि पाहि सर्वायुः सर्वायुर्मे सर्वायुरिति सर्व आयुः मे पाहि पाह्यग्ने अग्ने यत् यत्ते ते परम् परगुंहृत् हृन्नाम नामतौ तावा ये हि सगुं प्रभावहै प्रभावहै पाञ्चजन्येषु पाञ्चजन्येष्वपि पाञ्चजन्येष्विति पाञ्चजन्येषु अप्येधि येध्यग्ने अग्ने यावाः यावा अयावाः अयावा एवाः एवा उमाः उमाः सप्तः सप्तः सगरः सगरः सुमेकः सुमेक इति सुमेकः अग्निना विश्वासात् विश्वासात् सूर्येण सूर्येण स्वराट् स्वराट् कृत्वा स्वराटिति स्वराट् कृत्वा शचीपतिः शचीपतिर्षभेण ऋषभेण त्वष्टा त्वष्टा यज्ञेन यज्ञेन मघवान् मघवान् दक्षिणया मघवानिति मघवान् दक्षिणया सुवर्गः सुवर्गो मन्युनाः सुवर्ग इति सुवहाकः मन्युना वृत्रः वृत्रः सौहार्द्येन सौरहेति वृत्रः सौहार्द्येन तनूधाः तनूधा अन्नेन तनूधा इति तनूधाः अन्नेन गयः गयः पृथिव्या पृथिव्यासनोत् असनो दृग्भिः ऋग्भिरन्नादः ऋग्भिरित्युग्भिः अन्नादो वषट्कारेण अन्नाद इत्यन्नादः वषट्कारेणर्धः वषट्कारेणेति वषट्कारेण वृद्धः साम्ना
तनूपा विराजा तनूपा इति तनूपाः विराजा ज्योतिष्मान् विराजेति विराजा ज्योतिष्मान् ब्रह्मणा सोमपाः सोमपा गोभिः सोमपा इति सोमपाः गोभिर्यज्ञम् यज्ञम् दाधार क्षत्रेण मनुष्यानश्वेन अश्वेन च रथेन च वज्ऋतुभिः ऋतुभिरित्यतुभिः प्रभुः संवत्सरेण प्रभुरिति प्रभुः संवत्सरेण परिभुः संवत्सरेणेति संवत्सरेण परिभुस्तपसा परिभुरिति परिभुः तपसा अनाधिष्टः सूर्यः अनाधिष्ट इत्यनाधिष्टः सूर्यः सन् तनूभिरिति तनूभिः प्रजापतिर्मनसा प्रजापतिरिति प्रजापतिः मनसान्तः अन्धोच्छेदः अच्छेदो धाता अच्छेद इत्यच्छेदः धाता दीक्षायागम् सविता भृत्याम् पूषा सोमक्रयण्याम् वरुणः सोमक्रयण्यामिति सोमक्रयण्याम् वरुण उपनद्धोऽसुरः उपनद्ध इत्युपनद्धः असुरः क्रीयमाणो मित्रः क्रीतः शिपिविष्ट आसादितः शिपिविष्ट इति शिपिविष्टः आसादितो नरन्धिषः आसादित इत्यासादितः नरन्धिषः प्रोक्यमाणोऽधिपतिः प्रोक्यमान इति प्रउह्यमानः अधिपतिरागतः अधिपतिरित्यधिपतिः आगतः प्रजापतिः आगत इत्यागतः प्रजापतिः प्रणीयमानः प्रजापतिरिति प्रजापतिः प्रणीयमानोऽग्निः प्रणीयमान इति प्रणीयमानः अग्निराग्निध्वे बृहस्पतिः आग्निध्वैत्याग्निध्वे बृहस्पतिराग्निध्रात् प्रणीयमानः आग्निध्रादित्याग्निध्रात् प्रणीयमान इन्द्रः प्रणीयमान इति प्रणीयमानः इन्द्रो हविर्धाने दिदिः हविर्धान इति हविः धाने अदितिरासादितः आसादितो विष्णुः आसादित इत्यासादितः विष्णुरुपावक्रियमाणः उपावक्रियमाणोऽथर्वा उपावक्रियमाण इत्युपवक्रियमाणः अथर्वोपोक्तः उपोक्तो यमः उपोक्त इत्युप उत्तः यमोऽभिषुतः अभिषुतो पूतपाः अभिषुत इत्यभिषुतः अपूतपा आधूयमानः अपूतपा इत्यपूतपाः आधूयमानो वायुः आधूयमान इत्याधूयमानः वायुः पूयमानः पूयमानो मित्रः क्षीरश्रीः क्षीरश्रीर्मन्थी क्षीरश्रीरिति क्षीरश्रीः मन्थी सक्तुश्रीः सक्तुश्रीर्वैश्वदेवः सक्तुश्रीरिति सक्तुश्रीः वैश्वदेव उन्नीतः वैश्वदेव इति वैश्वदेवः उन्नीतो रुद्रः उन्नीत इत्युन्नीतः रुद्र आहुतः आहुतो वायुः आहुत इत्याहुतः वायुरावृत्तः आवृत्तो नृजक्षाः आवृत्त इत्यावृत्तः नृजक्षाः प्रतिख्यातः नृजक्षा इति नृजक्षाः प्रतिख्यातो भक्षः प्रतिख्यात इति प्रतिख्यातः भक्ष आगतः आगतः पितॄणाम् आगत इत्यागतः पितॄणाम् नाराशकुंसः नाराशकुंसोऽसुः असुरात्तः आत्तः सिन्धुः सिन्धुरवभृतम्
अवभृतमवप्रयन् अवभृतमित्यवभृतम् अवप्रयन् समुद्रः अवप्रयन्नित्यवप्रयन् समुद्रोऽवगतः अवगतः सलिलः अवगत इत्यवगतः सलिलः प्रप्लुतः प्रप्लुतः सुवः प्रप्लुत इति प्रप्लुतः सुवरुदृजम् उदृजम् गतः उदृजमित्युदृजम् गत इति गतः कृत्तिका नक्षत्रम् नक्षत्रमग्निः अग्निर्देवता देवताग्नेः अग्नेरुजः रुजस्थ स्थ प्रजापतेः प्रजापतेर्धातुः प्रजापतेरिति प्रजापतेः धातुः सोमस्य सोमस्यर्चे ऋचे त्वा रुचे रुचे त्वाद्युते द्युते त्वा भासे भासे त्वाज्योतिषे ज्योतिषे त्वा रोहिणी रोहिणी नक्षत्रम् नक्षत्रम् प्रजापतिः प्रजापतिर्देवता प्रजापतिरिति प्रजापतिः देवता मृगशीर्षम् मृगशीर्षम् नक्षत्रम् मृगशीर्षमिति मृगशीर्षम् नक्षत्रकुं सोमः सोमो देवता देवतार्द्रा आर्द्रा नक्षत्रम् नक्षत्रको रुद्रः रुद्रो देवता देवता पुनर्वसु पुनर्वसु नक्षत्रम् पुनर्वसु इति पुनः वसु नक्षत्रमदितिः अदितिर्देवता देवता तिष्यः तिष्यो नक्षत्रम् नक्षत्रम् बृहस्पतिः बृहस्पतिर्देवता देवता श्रेषाः आश्रेषा नक्षत्रम् आश्रेषा इत्याश्रेषाः नक्षत्रम् सर्पाः सर्पा देवता देवता मघाः मघा नक्षत्रम् नक्षत्रम् पितरः पितरो देवता देवता फल्गुनी फल्गुनी नक्षत्रम् फल्गुनी इति फल्गुनी नक्षत्रमर्यमा अर्यमा देवता देवता फल्गुनी फल्गुनी नक्षत्रम् फल्गुनी इति फल्गुनी नक्षत्रम् भगः भगो देवता देवता हस्तः हस्तो नक्षत्रम् नक्षत्रम् सविता सविता देवता देवता चित्रा चित्रा नक्षत्रम् नक्षत्रमिन्द्रः इन्द्रो देवता देवता स्वाती स्वाती नक्षत्रम् नक्षत्रम् वायुः वायुर्देवता देवता विशाखे विशाखे नक्षत्रम् विशाखे इति विशाखेः नक्षत्रमिन्द्राग्नी इन्द्राग्नी देवता इन्द्राग्नी इन्द्र अग्नि देवतानुराधाः अनुराधा नक्षत्रम् अनुराधा इत्यनुराधाः नक्षत्रम् मित्रः मित्रो देवता देवता रोहिणी रोहिणी नक्षत्रम् नक्षत्रमिन्द्रः इन्द्रो देवता देवता विचृतौ विचृतौ नक्षत्रम् विचृता विधि विचृतौ नक्षत्रम् पितरः पितरो देवता देवताषाढाः अषाढा नक्षत्रम् नक्षत्रमापः आपो देवता देवताषाढाः अषाढा नक्षत्रम् नक्षत्रम् विश्वे विश्वे देवाः देवा देवता देवता श्रोणा श्रोणा नक्षत्रम् नक्षत्रम् विष्णुः विष्णुर्देवता देवता श्रविष्ठाः श्रविष्ठा नक्षत्रम् नक्षत्रम् वसवः वसवो देवता देवता शतभिषक् शतभिषक् नक्षत्रम् शतभिषगिति शतभिषक् नक्षत्रमिन्द्रः इन्द्रो देवता देवता प्रोष्ठपदाः प्रोष्ठपदा नक्षत्रम् प्रोष्ठपदा इति प्रोष्ठपदाः नक्षत्रमजः अज एकपात्
एकपाद्देवता एकपादित्येकपाद् देवता प्रोष्ठपदाः प्रोष्ठपदा नक्षत्रम् प्रोष्ठपदा इति प्रोष्ठपदाः नक्षत्रमहिः अहिर्बुद्ध्रियः बुद्ध्रियो देवता देवता रेवती रेवती नक्षत्रम् नक्षत्रम् पूषा पूषा देवता देवता अश्वयुजौ अश्वयुजौ नक्षत्रम् अश्वयुजावित्यश्वयुजौ नक्षत्रमश्विनौ अश्विनौ देवता देवतापभरणीः अपभरणीर्नक्षत्रम् अपभरणीरित्यपभरणीः नक्षत्रम् यमः यमो देवता देवता पूर्णा पूर्णा पश्चात् पश्चाद्यत् यत्ते ते देवाः देवा अदधुः अदधुरित्यदधुः मधुश्च च माधवः माधवश्च च वासन्तिकौ वासन्तिका ऋतु ऋतु शुक्रः ऋतु इत्यृतु शुक्रश्च च शुचिः शुचिश्च च ग्रैष्मौ ग्रैष्मा ऋतु ऋतु नभः ऋतु इत्यृतु नभश्च च नभस्यः नभस्यश्च च वार्षिकौ वार्षिका ऋतु ऋतु इषः ऋतु इत्यृतु इषश्च चोर्जः ऊर्जश्च च शारदौ शारदा ऋतु ऋतु सहः ऋतु इत्यृतु सहश्च च सहस्यः सहस्यश्च च हैमन्तिकौ हैमन्तिका ऋतु ऋतु तपः ऋतु इत्यृतु तपश्च च तपस्यः तपस्यश्च च शैशिरौ शैशिरा ऋतु ऋतु अग्नेः ऋतु इत्यृतु अग्नेरन्तश्लेषः अन्तश्लेषोऽसि अन्तश्लेष इत्यन्तः श्लेषः असि कल्पेताम् कल्पेताम् द्यावा पृथिवी कल्पन्ताम् द्यावा पृथिवी इति द्यावा पृथिवी कल्पन्तामापः आप ओषधीः ओषधीः कल्पन्ताम् कल्पन्तामग्नयः अग्नयः पृथक् पृथक् मम मम ज्येष्ठ्याय ज्येष्ठ्याय सव्रताः सव्रता ये सव्रता इति सव्रताः ये अग्नयः अग्नयः समनसः समनसोऽन्तरा समनस इति समनसः अन्तरा द्यावा पृथिवी शैशिरौ द्यावा पृथिवी इति द्यावा पृथिवी शैशिरा ऋतु ऋतु अभि ऋतु इत्यृतु अभिकल्पमानाः कल्पमाना इन्द्रम् इन्द्रमिव इव देवाः देवाभि संविशन्तु विशन्तु संयत् संयच्च संयदिति संयत् च प्रचेताः प्रचेताश्च प्रचेता इति प्रचेताः चाग्नेः अग्नेः सोमस्य सोमस्य सूर्यस्य सूर्यस्योग्रा उग्रा च भीमा भीमा च पितृणा पितृणा यमस्य यमस्येन्द्रस्य इन्द्रस्य ध्रुवा ध्रुवा च पृथिवी पृथिवी च देवस्य देवस्य सविदुः सवितुर्मरुताः मरुताम् वरुणस्य वरुणस्य धर्त्री धर्त्री च धरित्री धरित्री च मित्रावरुणयोः मित्रावरुणयोर्मित्रस्य मित्रावरुणयोरिति मित्रावरुणयोः मित्रस्य धातुः धातुः प्राची प्राची च प्रतीची प्रतीची च वसूनागो रुद्राणाम् रुद्राणामादित्यानाम् आदित्यानाम् ते धिपदयः
अधिपतयस्तेभ्यः अधिपतय इत्यधिपतयः तेभ्यो नमः नमस्ते ते नः नो मृडयन्तु ते यम् यद्विष्मः द्विष्मो यः यश्च च नः नो द्वेष्टिदम् तम् वः वो जम्भे दधामि सहस्रस्य प्रमासि प्रमेदि प्रमा सहस्रस्य प्रतिमा असि प्रतिमेदि प्रतिमा असि सहस्रस्य विमा असि विमेदि विमा असि सहस्रस्योन्मा उन्मा असि उन्मेत्युदमा असि सहस्रोऽसि असि सहस्राय त्वेमाः इमा मे अग्नेः अग्न इष्टका धेनवः सन्त्वेका एका च शतम् च सहस्रम् चायुधम् अयुधम् च नियुतम् नियुतम् च प्रयुतम् च प्रयुतमिति प्रयुतम् चार्बुदम् च न्यर्बुदम् च न्यर्बुदमिति अर्बुदम् च समुद्रश्च च मध्यम् च चान्तः अन्तश्च च परार्धश्च परार्ध इति पर अर्थः क्षेमाः इमाने मे अग्नेः अग्न इष्टका धेनवः सन्तु षष्टिः अयुधमक्षीयमाणाः ऋतस्था इत्यर्थस्थाः स्थर्ता वृधो घृतश्च्युतः ऋतावृध इत्यर्थवृधः घृतश्च्युतो मधुश्च्युतः घृतश्च्युत इति घृतश्च्युतः मधुश्च्युत ऊर्जस्वतीः मधुश्च्युत इति मधुश्च्युतः ऊर्जस्वती स्वधाविनीः स्वधाविनीस्ताः स्वधाविनीरिति स्वधाविनीः तामे मे अग्नेः अग्न इष्टका धेनवः सन्तु विराजो नाम विराज इति विराजः नाम कामदुघा अमुत्र कामदुघा इति कामदुघाः अमुष्मिन् लोक इति लोके समिदिति दिशामाशयानः नः सुपर्विन्मधोः सुपर्विदिति सुवहाविद् मधोरतः अधो माधवः पात्वस्मान् अस्मानित्यस्मान् अग्निर्देवः देवो दुष्टरीदुरदाभ्यः अदाभ्य इदम् क्षत्रजो रक्षतु पात्वस्मान् अस्मानित्यस्मान् रथन्तरगुं सामभिः रथन्तरमिति रथन्तरम् सामभिः पातु सामभिरिति सामभिः पात्वस्मान् अस्मान् गायत्री छन्दसाम् विश्वरूपेति विश्वरूपा त्रिवृन्नः त्रिवृद् नो विष्ठया स्तोमः विष्ठयेति विष्ठया स्तोमो अह्नागुं समुद्रो वात इदमोजः ओजः पिबर्त्विति पिबर्तु
उग्रादिशाम् दिशामभिभूतिः अभिभूतिर्वयोधाः अभिभूतिरित्यभिभूतिः वयोधाः शुचिः वयोधा इति वयः धाः शुचिः शुक्रे शुक्रे अहनि अहन्योजसीना ओजसीनेत्योजसीना इन्द्राधिपतिः अधिपतिः पिपृतात् अधिपतिरित्यधिपतिः पिपृतादतः अतो नः नो महि महि क्षत्रम् क्षत्रम् विश्वतः विश्वतो धारय धारयेदम् इदमिदम् बृहत्साम साम क्षत्रभृत् क्षत्रभृद्वृद्धवृष्णियम् क्षत्रभृदिति क्षत्रभृद् वृद्धवृष्णियम् दृष्टुभा वृद्धवृष्णियमिति वृद्धवृष्णियम् दृष्टुभौजः ओजः शुभिदम् शुभिदमुग्रवीरम् उग्रवीरमित्युग्रवीरम् इन्द्रस्तोमेन स्तोमेन पञ्चदशेन पञ्चदशेन मध्यम् पञ्चदशेनेति पञ्चदशेन मध्यमिदम् इदम् वातेन वातेन सगरेण सगरेण रक्ष रक्षेति रक्ष प्राचीदिशाम् दिशाकुम् सहयशाः सहयशा यशस्वती सहयशा इति सहयशाः यशस्वती विश्वे विश्वे देवाः देवाः प्रावृषाः प्रावृषाह्नाः अह्नाकुम् सुवर्वती सुवर्वतीति सुवहावती इदम् क्षत्रम् क्षत्रम् दुष्टरम् दुष्टरमस्तु अस्तोजः ओजोऽनाधृष्टम् अनाधृष्टकुम् सहस्रियम् अनाधृष्टमित्यनाधृष्टम् सहस्रियकुम् सहस्वत् सहस्वदिति सहस्वत् वैरूपे सामन्य सामन्निह इह तच्छकेम शकेम जगत्या जगत्यैनम् येनम् विक्षु विक्ष्वा आवेशयामः वेशयाम इति वेशयामः विश्वे देवाः देवाः सप्तदशेन सप्तदशेन वर्चः सप्तदशेनेति सप्तदशेन वर्च इदम् इदम् क्षत्रम् क्षत्रकुम् सलिलवातम् सलिलवातमुग्रम् सलिलवातमिति सलिलवातम् उग्रमित्युग्रम् धर्त्री दिशाम् दिशाम् क्षत्रम् क्षत्रमिदम् इदम् दाधार दाधारोपस्था उपस्थाशानाम् उपस्थेत्युपस्था आशानाम् मित्रवद् मित्रवदस्तु मित्रवदिति मित्रवत् अस्तोजः ओज इत्योजः मित्रावरुणा शरदा मित्रावरुणेति मित्रावरुणा शरदाह्नाम् अह्नाम् चिकित्नो चिकित्नो अस्मै चिकित्नो इति चिकित्नो अस्मै राष्ट्राय राष्ट्राय महि महि शर्म शर्म यच्छदम् यच्छदमिति यच्छदम् वैराजे सामन्य सामन्नधि अधि मे मनीषा मनीषानुष्टुभा अनुष्टुभा सम्भृतम् अनुष्टुभेत्यनुस्तुभा सम्भृतम् वीर्यम् सम्भृतमिति सम्भृतम् वीर्यगुम् सह सह इति सह इदम् क्षत्रम् क्षत्रम् मित्रवत् मित्रवदार्द्रदानु मित्रवदिति मित्रवत् आर्द्रदानु मित्रावरुणा आर्द्रधान्वित्यार्द्रधानु मित्रावरुणा रक्षतम् मित्रावरुणेति मित्रावरुणाः रक्षतमाधिपत्यैः आधिपत्यैरित्याधिपत्यैः सम्राड्दिशा सम्राडिति सम्राड् दिशाकुम् सहसाम्नि सहसाम्नि सहस्रति सहसाम्नीति सहसाम्नि सहस्रद्ऋतुः ऋतुर्हेमन्तः हेमन्तो विष्ठया विष्ठयानः
पृष्ठयेति स्थया नः पिबर्तु पिबर्त्विति पिबर्तु अवस्युवाता बृहतीः अवस्युवाता इत्यवस्युवाताः हरिः ॐ श्रियकान्ताय कल्याण निधये निधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्। ఓం